श्री गुरुभ्यो नमः। केन्द्रीय संस्कृत विश्वविद्यालयस्य श्री राजीव गांधी परिसरस्य भारतीय दर्शनानुसंधान केंद्र द्वारा प्रचाल्यमाना इयं दिनत्रयव्यापिनी संगोष्ठी भारतीय दर्शनेषु प्रत्यक्ष प्रमाण विमर्शः इति विषयमधिकृत्य तत्र तृतीयदिनस्य द्वितीयसत्रे वयं सर्वेपि समुपस्थिताः स्मः। सर्वेषाम् एकवाक्येन स्वागतं व्याहृत्य अत्र आध्यक्षं पदम् अलङ्कुर्वन्ति शिक्षाशास्त्र विभागस्य आचार्याः, अस्य परिसरस्य उपनिदेशकाः आचार्याः चन्द्रकान्त भट्टवर्याः। इमे मीमांसा काव्य साहित्यादिषु कृतभूरिपरिश्रमाः एतेभ्यः पुष्पं प्रदाय स्वागतं व्याहरन्तु इति मीमांसा विद्याशाखायाः आचार्यान् ताताचार्यान् सम्प्रार्थये। एवमेव गोविंद गोपालकृष्ण महोदयाः एतानपि सभाजयन्तु इति आचार्यान् प्रार्थये। तथैव एवम् आदर्श विनायक भट्टाः एतेभ्यः पुष्पं प्रदाय स्वागतं व्याहरन्तु इति प्रार्थये। अधुना डॉक्टर गोविंद गोपालकृष्ण हेगड़े वर्याः प्रार्थ्यन्ते सविकल्पकमेव प्रत्यक्षम् इति मतविमर्शः इति विषयमधिकृत्य स्वीयं पत्रं प्रस्तुवन्तु इति। विशुद्ध ज्ञान देहाज त्रिवेदी दिव्यचक्षुषे श्रेयः प्राप्ति निमित्ताज नमः सोमार्थधारिणे। श्री गुरुभ्यो नमः। नमः सभाजी। सभाध्यक्षान् नमस्कृत्य उपस्थितेभ्यः सर्वेभ्यः विद्वद्भ्यः अभिवन्द्य निर्दिष्टे सविकल्पकमेव प्रत्यक्षम् इति विचारः इत्ययं विषयः यथामति प्रस्तूयते। द्वादशाध्यायात्मक पूर्वमीमांसायां यथा अनुष्ठानोपयोगी स्यात् तथा धर्मो विचारितः। धर्मे च चोदना एव प्रमाणं चोदना प्रमाणमेव इति चोदनालक्षणोऽर्थो धर्मः इति सूत्रे प्रतिज्ञा कृता। तत्र भाष्यकारैः युक्तिरपि प्रदर्शिता। चोदना हि भूतं भवन्तं भविष्यन्तं सूक्ष्मं व्यवहितं विप्रकृष्टम् एवं जातीयकम् अर्थं शक्नोति अवगमयितुं नान्यत् किञ्चनेन्द्रियम् इति। तत्र शब्दसामान्यस्य अयं स्वभावः यत् इन्द्रियाद्यगम्यं भूतं भविष्यद् अर्थबोधनम्। तत्र इदानीं भावी धर्मे प्रत्यक्षा चोदना एव प्रमाणं भवति, अतिरिक्तं प्रमाणं तत्र निमित्तं न भवति इति उक्तं चेत् किमर्थं प्रत्यक्षादिप्रमाणानाम् अनिमित्तता भावी धर्मे किमर्थम् अनिमित्तता इति चेत् एवं लक्षणकं हि तत् इति तत्र भाष्ये निरूपणं कृतम्। तर्हि इदानीं सत्संप्रयोगे पुरुषस्य इन्द्रियाणां बुद्धिजन्मा तत्प्रत्यक्षम् अनिमित्तं विद्यमानोपलम्बनत्वात् इति चतुर्थं सूत्रं प्रणीतम्। अत्र प्रत्यक्षं विद्यमानोपलम्बनम् इत्यतः भाविधर्मे प्रत्यक्षं प्रमाणं भवितुं नार्हति। इदं सूत्रं भवदासादिभिः द्विधा कृत्वा तत्र विचारः कृतः। तत्संप्रयोगे पुरुषस्य इन्द्रियाणां बुद्धिजन्म तत्प्रत्यक्षम् इति पर्यन्तं प्रत्यक्षलक्षणपरम् इदम् अनिमित्तं विद्यमानोपलम्बनत्वात् इति प्रत्यक्षस्य धर्मे अनिमित्तता बोध्यते इत्युच्यते। यदि एवं वर्णनं क्रियते, इदं तु ह्यः किञ्चित् विचारितम्, अतः शीघ्रं समापयामि। तत्र प्रत्यक्ष एवं लक्षणं यदि कथ्यते तर्हि अनुमानादीनामपि लक्षणं कथनीयं स्यात्। तत्तु नोक्तं, केवलं प्रत्यक्षलक्षणमात्रम् उक्तम्। अपि च चोदनालक्षणोऽर्थो धर्मः इत्यत्र चोदना एव धर्मे प्रमाणं
चोदना प्रमाणमेव इति या प्रतिज्ञा कृता प्रतिज्ञायाः अस्य विचारस्य च प्रत्यक्षलक्षणविचारस्य च सङ्गतिः न स्यात्। एवं तत्र अनुमानादिलक्षणं प्रत्यक्षपूर्वकम् अनुमानादीनां लक्षणं किम् इत्युक्ते प्रत्यक्षपूर्वकत्वम् इति उच्यते चेत् इदम् अयम् अंशः एतादृशलक्षणकथनेन अवगम्यते इति चेत् तत्र केवलं प्रत्यक्षलक्षणकथनमात्रेण अनुमानादीनां प्रत्यक्षपूर्वकत्वं साधयितुं न शक्यते। अस्तु, इदानीं प्रत्यक्षादिकं धर्मे प्रमाणं न भवति इति इत्युक्ते चोदना एव प्रमाणम् इत्यनेन चोदनातिरिक्तं लौकिकप्रमाणं यत् प्रत्यक्षादिकमस्ति तत् धर्मे प्रमाणं भवितुं नार्हति इति उक्तं भवति। तर्हि किं नाम प्रत्यक्षं? प्रत्यक्षस्य स्वरूपावगमः नास्ति चेत् तस्य धर्मे अप्रामाण्यं साधयितुं न शक्यते इत्यतः इदं सूत्रम् इत्युक्ते खण्डशः प्रत्यक्ष प्रमाणस्वरूपावगमनार्थम् इदं सत्संप्रयोगे पुरुषस्येन्द्रियाणां बुद्धिजन्म तत्प्रत्यक्षम् इति पर्यन्तः भागः अपेक्षितः इति चेत् सम्भवत्येकवाक्यत्वे वाक्यभेदश्च नेष्यते इत्युच्यते। तत्र यदि एकवाक्यत्वं साधयितुं शक्यते तर्हि किमर्थं तत्र वाक्यभेदः आश्रयणीयः? वाक्यभेदः दोषाय भवति इत्यतः इदं सूत्रं न प्रत्यक्ष प्रमाणनिरूपणार्थम् इदं न प्रवृत्तं, किन्तु भावी धर्मे प्रत्यक्षादिकं निमित्तं न भवति इत्येतदर्थमेव इदं सूत्रम्। तर्हि इदानीम् इन्द्रियार्थसन्निकर्षानन्तरं पुरुषस्य या बुद्धिः जायते अथवा यज्ञानं जायते तत् प्रत्यक्षं, तच्च द्विविधं निर्विकल्पकं सविकल्पकं चेति। तत्र इन्द्रियार्थसन्निकर्षानन्तरं द्रव्यस्वरूपमात्रावगाही शब्दानुगमशून्यं यत् समुग्धज्ञानं जायते तत् विशिष्टकल्पनाभावात् तत् निर्विकल्पकम् इत्युच्यते। किं नाम सविकल्पकम् इत्युक्ते इन्द्रियार्थसन्निकर्षानन्तरं शब्दस्मरणसहकृतं जात्यादिविशिष्टवस्तुविषयं रक्तोऽयं घटोऽयम् इत्यादि व्यक्तविज्ञानं तत् सविकल्पकम् इत्युच्यते। इदानीं केषां पक्षः? मीमांसकानां पक्षः। अत्र मतभेदः अस्ति इति वा? न, तत्र शब्दविषयकम् इत्युक्तं खलु, विषयी भवति इति। न तथा नास्ति। न नैयायिकानां मते नास्ति, किन्तु व्याकरणपक्षः अङ्गीक्रियते वा अथवा नैयायिकोक्तरीत्या स्वीक्रियते वा इति संशयात् पृष्टम्। एकं ज्ञानं जायते, तदनन्तरं शब्दकल्पनायुक्तमपि एकं ज्ञानं जायते, तदपि प्रत्यक्षमेव इति तादृशम् अत्रापि स्वीक्रियते। परन्तु शब्दांशे स्मृतिर्वा भवतु, परन्तु अंशतः मीमांसकानां मते किमस्ति, एकं ज्ञानम् अंशतः प्रत्यक्षम् अंशतः स्मृति इति स्वीकर्तुं शक्यते मीमांसकानां। शब्दकल्पनानुविद्धं ज्ञानं तु तादृशं भवितुम् अर्हति यदि शब्दस्य प्रत्यक्षता नास्ति तदंशे स्मरणं। तर्हि इदानीं सविकल्पकस्यापि प्रत्यक्षत्वम् अस्ति। ततः परं पुनर्वस्तु धर्मजात्यादिभिर्यया बुद्ध्यावसीयते सापि प्रत्यक्षत्वेन सम्मता इत्युक्तम्। तत्र निर्विकल्पकोत्तरं तत्र जात्यादि विशिष्टतया या बुद्धिः जायते तस्यापि प्रत्यक्षत्वेन सम्मतिः अस्ति इति। इदानीं प्रश्नः, तत्र बुद्धिं प्रति इन्द्रियं कारणं भवति। तत्र इन्द्रिये ज्ञानं भवितुं नार्हति इत्यतः स्मृत्यनर्हत्वात् तत्र इदानीं स्मरणसहकृतं यत् इन्द्रियजन्यं ज्ञानम् इदं सविकल्पकं भवति। तर्हि इन्द्रियार्थसन्निकर्षजन्यं ज्ञानमात्रं यदि प्रत्यक्षम् इत्युच्यते तर्हि सविकल्पकस्य कथं प्रत्यक्षत्वम्? एवं अपि च तत्र इदानीं स्मरणम् अपेक्षते, स्मृतिः। तत्र इन्द्रिये स्मृतिः भवितुं संस्काराभावात् संस्कारजन्यं ज्ञानं स्मृतिः तत्र भवितुं नार्हति इत्यतः इदानीं तस्य इन्द्रियजन्यत्वं न स्यात् सविकल्पकस्य।
तत्र इन्द्रियस्य स्मृतिः न सम्भवति अचेतनत्वं तादृशविषयः अत्र आगतम् ए। स्मरणापेक्षत्वात् इदानीं सविकल्पकज्ञानं सविकल्पकम् इन्द्रियजं न भवति। हा। इन्द्रियजं किमर्थं न भवति इत्युक्ते तत्र इन्द्रियस्य स्मृत्यनर्हत्वात्। इत्युक्ते इदानीं कः अभिप्रायो जातः? अभिप्रायः कः इत्युक्ते हा। पूर्वं वस्तु प्रत्यक्षं भवति, तत्र निर्विकल्पकज्ञानं भवति, तदनन्तरं किं भवति, निर्विकल्पकज्ञाने यन्न भासते तदपि तादृशशब्दः अपि सविकल्पकज्ञाने भासते, तत्र च नामस्मरणम् अपेक्षितम् इति मन्यताम्। अथवा यत्र सन्निकर्षः नास्ति तादृशः अपि अंशः भासते, सुरभिचन्द्रम् इत्यादि, तादृशस्थले तस्य वस्तुनः स्मृतिः अपेक्षिता। सा च स्मृतिः केवलम् इन्द्रियेण न भवति। यदि केवलम् इन्द्रियेण भवेत् तर्हि इन्द्रियजन्यत्वात् सविकल्पकज्ञानं यद्भवति सुरभिचन्द्रम् इति वा देवदत्तोऽयम् इति वा ज्ञानं तदपि प्रत्यक्षमिति अङ्गीकर्तुं शक्नुमः। अत्र संस्कारापेक्षत्वात् इन्द्रियेण तु स्मृतिः न जायते इति कृत्वा इन्द्रियसन्निकर्षमात्रजन्यत्वं नास्ति। तस्मात् प्रत्यक्षत्वं न स्यात्। सविकल्पकज्ञानस्य नामादिकल्पनस्य प्रत्यक्षत्वं न स्यात् इति। तत्र तु प्रत्यक्षत्वं नैव स्वीक्रियते इत्येव खलु उक्तं नामादि विषये। तर्हि इदं कथं वक्तुं शक्यते? इन्द्रियजन्यत्वं नास्ति इदानीम्। अथवा एवं वक्तव्यं स्यात्, तत्र यथा भाष्यादिषु उक्तं न्यायभाष्यादिषु इन्द्रिय आश्रितं न स्यात् इति। प्रत्यक्षम् इन्द्रियजन्यं न स्यात् इत्युक्ते इन्द्रियजन्यत्वं तु स्वीक्रियते एव खलु, इन्द्रिय अग्रे सन्निकर्षस्तु अपेक्षते एव किल। सत्यं, केवलम् इन्द्रियं प्रत्यक्षस्य आश्रयः न स्यात् इति वा? तदभिप्रायेण उक्तं वा? आत्मा एव आश्रयः। आत्मा एव आश्रयः। ज्ञानं कुत्र भवति इत्युक्ते आत्मन्येव। इदानीं तु स्मरणात्मकं यत् ज्ञानमस्ति तत् इन्द्रिये नास्ति इत्यतः इन्द्रियेण न भवति इत्यतः इन्द्रियजं सविकल्पकं न भवति। सविकल्पकस्य इन्द्रियजत्वा हानो किं बाधकम्? किं नाम प्रत्यक्षम् इत्युक्ते इन्द्रियजन् न इदानीं स्मरणं न भवति मास्तु, अनुमितिः न भवति इत्यतः इदानीम् इन्द्रियजन्यं ज्ञानं प्रत्यक्षं न भवितुमर्हति इति वक्तुं शक्यते वा? प्रश्नः एतावनेव भवति। सविकल्पकस्य इन्द्रियजन्यत्वं साधनीयम्। एवं तर्हि इदानीं तु इन्द्रिये तत्र स्मरणं भवितुं नार्हति इत्यतः इन्द्रियेण स्मरणं भवितुं नार्हति इत्यतः इदानीं तु इन्द्रियजन्यत्वं न स्यात्। स्मरणस्य इन्द्रियजन्यत्वं न स्यात्। न न स्मरणसहितं खलु प्रत्यक्षं तत्र सविकल्पके अस्ति। स्मरणसहितम् इत्यस्य कः अभिप्रायः? अग्रे उच्यते स्मृतार्थविषयक पूर्वं किञ्चित् दृष्टं, तस्मिन् अंशे स्मरणं स्वीक्रियते इत्युक्तं। तस्मिन् अंशे तु प्रत्यक्षत्वं नास्ति, न स्वीक्रियते। तथा अत्र अग्रे तेनेन्द्रियार्थसम्बन्धे विद्यमाने स्मरन्नपि विकल्पयन् स्वधर्मेण वस्तु प्रत्यक्षवान् नरः इति अस्ति। पूर्वं किञ्चित् दृष्टं, जात्यादिकं दृष्टं चेत् इदानीं तस्य पुनः दर्शनेन इदानीं तु इन्द्रिय व्यापारः वर्तते। स्मरणम् अपि किं करोति इत्युक्ते पुरतः यद्वस्तु वर्तते तदीयधर्मत्वेन तस्य ग्रहणं भवति, तदानीमेव तस्य सविकल्पकः अपेक्षते इत्युक्तं भवति। अयं घटः इति यदा ग्रहणं भवति तदानीं घटत्वं घटः एतदुभयं गृह्यते। घटत्वे अनुवृत्तिरपि गृह्यते, पूर्वघटत्वे घटेपि घटत्वम् इदानीमपि घटत्वं, तदर्थं किञ्चित् स्मरणम् अपेक्षितमेव भवति। नाम संस्कारापेक्षा अस्ति इति तत्रैव पर्यवसानं भवति। अतः एवं वक्तव्यं, तर्हि संस्कारजन्यत्वम् अस्ति इति कृत्वा सविकल्पकस्य संस्कारः कारणमित्यतः अतः सविकल्पकस्य प्रत्यक्षत्वं वक्तुं न शक्यते इत्यत्र पर्यवसानं भवति। किन्तु इदमपि कदा वक्तव्यम् इत्युक्ते अंशतः प्रत्यक्षम् इति इदानीम् आच्छादनीयं, तन्न वक्तव्यं, तदनुक्त्वा एव इदं प्रतिपादनीयं भवति। इदानीं किं भवति, अत्र घटत्वं घटान्तरेपि घटत्वम् एतदुभयं यदा गृह्यते तदानीमेव अयं घटः इति तत्र घटत्वे अनुवृत्तिः गृहीता भवति। अत्र पूर्वत्र घटत्वं दृष्टम् इति इदं स्मर्यते, परन्तु अत्र घटत्वम् इति तु प्रत्यक्षेण भासते। एवम् अतः अयं घटः
इति यज्ञानं घटत्वघटोभयविषयकं यज्ञानं तत्र स्मृतिरपि अपेक्षिता इन्द्रियसन्निकर्षोऽपि अपेक्षितः इति कृत्वा घटत्वांशे स्मृतित्वमस्तु नाम परन्तु घटत्वांशे एव प्रत्यक्षता अपि अस्ति। न स्मृतित्वम् इति मास्तु, अथवा एवं रीत्या इति स्मृतित्वं न भाति। स्यात् नाम यदि- संस्कारजन्यत्वात् स्मृतित्वम् इति किल भवताम् आशयः। प्रायः आकारस्य नियमनार्थं संस्कारस्य कारणत्वं स्वीक्रियते इति नो उच्यते चेत् खलु। नो चेत् इदानीं इदानीं किं प्रथम भवति, अयं घटः इत्येव बुद्धिः जायते इत्यादि विचारः कश्चन कृतः, तदानीम् अयं घटः इत्येव ज्ञानं कुतो जायते इति चेत् तदानीं पूर्वं संस्कारस्य अपेक्षा अस्ति इति कश्चन पक्षः वर्तते। अतः इदानीं सविकल्पकस्य उत्पत्तौ संस्कारस्य अपेक्षा अस्ति। आकारः तत्र आकारं नियमयति संस्कारः, तस्मात् संस्कारजन्यत्वात् इदं प्रत्यक्षं न भवितुम् अर्हति इति आक्षेपः पर्यवस्यति इति भाति। स्मरणमपि अपेक्षितं। स्मरणमेव स्मरणम् इत्यत्र संस्कारः इत्यर्थ एव स्वीकरणीयः। अतः स्मरणमिति पृथक् अपेक्षते इति न वक्तव्यम्, अपेक्षा नास्ति। नो चेत् इदानीं तत्र स्मरणं यदि नापेक्षते तर्हि प्रथमसन्निपाते एव किमर्थं सविकल्पकस्य ग्रहणं न भवति? नाम सविकल्पकं किमर्थं नोत्पद्यते इति प्रश्नः। एवं ग्रहणं तदेव मास्तु, सविकल्पकं कुतो नोत्पद्यते, सत्यं तदेव विशेषणज्ञानं नास्ति इति मत्वा सत्यं प्रश्नः। तदर्थं स्मृतिः अपेक्षते खलु। तथा उच्यते चेत् इदानीं निर्विकल्पकं भवति इति। निर्विकल्पके घटत्वादिकं न भासते इति पक्षे इयं शङ्का सुलभतया उपपादयितुं शक्यते। निर्विकल्प तथा स्वीकृत्य गच्छामः, केवलं व्यक्तिमात्रं भासते निर्विकल्पके, तर्हि व्यक्त्या जातिस्मरणं स्मृतजातिविशिष्टव्यक्तिभानं सविकल्पके। एवं चेत् सविकल्पकज्ञाने स्मृतिरपि कारणं भवति इति कृत्वा कथं तत् प्रत्यक्षमिति व्यवहर्तुं शक्यते इति। यतः इन्द्रियेण जायमानं ज्ञानं प्रत्यक्षम्, इदानीं स्मरणेन जायते इति केवलम् इन्द्रियमात्रजन्यं ज्ञानं प्रत्यक्षं न। न स्मरणमिति तैः आनीतं, किञ्चित् स्मरणमिति तैः आनीतं भवद्भिः। केवलम् इन्द्रियमात्रजन्यं स्यात् इत्युक्ते घटस्य प्रत्यक्षं तेन घटत्वस्य स्मरणं तेन च अयं घटः इति प्रत्यक्षम् इति क्रमः। तर्हि घटत्वस्य स्मरणमस्ति, स्मरणेन च अयं घटः इति प्रत्यक्षं जायते, स्मरणजन्यत्वात् इदं प्रत्यक्षं न स्यात् इति आक्षेपः। केवलं तत्र स्मरणजन्यत्वं नास्ति, तत्र इन्द्रियजन्यत्वम् इन्द्रियव्यापारोऽपि अस्ति। तदेव समाधानं। इन्द्रियव्यापारोऽपि अस्ति। इतः प्राक् इदमपि वक्तव्यं। स्मरन्नपि पूर्वदृष्टं स्मरन्नपि तत्र किं विकल्पयन् स्वधर्मेण वस्तु प्रत्यक्षवान् नरः। स्वधर्मेण तत्र विद्यमाने इन्द्रियार्थसन्निकर्षमात्रजन्यं ज्ञानं प्रत्यक्षम् इति स्वीकृत्य अत्र इदानीं प्रत्यक्षत्वं न स्यादिति आपादनं कृतं, किन्तु केवलम् इन्द्रियमात्रजन्यं प्रत्यक्षं नास्ति इति। तर्हि इदानीं प्रथमसन्निपाते एव समयः नास्ति, किन्तु तत्र स्मरणमिति किमर्थं सन्निकर्षः न भवति वा, न अङ्गीक्रियते वा, संयुक्ततादात्म्यम् इत्यादिकम् उच्यते। तथा सति इन्द्रियसन्निकर्षं मात्रम् अस्ति चेत् प्रथमसन्निपाते एव किमर्थं सविकल्पकज्ञानं नोत्पद्यते? न प्रथमसन्निपाते सविकल्पकज्ञानम् इति नोच्यताम्, विशिष्टज्ञानं प्रति विशेषणज्ञानम् अपेक्षते, तदङ्गीकुर्मः। तदेव किन्तु निर्विकल्पके स्मरणरूपम् इति। निर्विकल्पकेऽपि जातिः कुतः विषयो न भवति इति प्रश्नः। अन्यज्ञानं कल्पनीयं स्मरणं। तत्र तु इदमेव वक्तव्यं, पूर्वं मया यथा उक्तं। जातेः अतीन्द्रियत्वं स्वीकरणीयं। न तथा नास्ति, भाट्टमते तथा न स्वीक्रियते। तत्र जातिः अपि भासते, व्यक्तिः भासते, परन्तु तत्र व्यावृत्तिः अनुगमः इति एतत् न भासते। नाम तद्भवति, तन्न भासते। सविकल्पकज्ञाने व्यावृत्त्यनुगमो अपि भासेते। सम्यक् व्यावृत्त्यनुगमयोः भासार्थं पूर्वस्मरणम् आवश्यकमेव। न पूर्वं ज्ञानम् अपेक्षते, स्मरणमेव अपेक्षते इति नास्ति किल। पूर्वं ज्ञानम् अपेक्षते इत्येव खलु। न स्मरणम् अपेक्षते, कथम् अनुगमः ज्ञातव्यश्चेत्। अनुगमः ज्ञानार्थं वा? जातो अनुगमः भासते, अस्मिन् घटेपि घटत्वं, घटान्तरेपि घटत्वं, घटान्तरं तु इदानीं सन्निकृष्टं नास्ति, घटान्तरस्य स्मरणम्। अतः सविकल्पकज्ञानं स्मृतिव्यवहितं भवति इति वक्तव्यं भवति। अनुगतत्वरूपधर्मः तत्र प्रतीयते इति वक्तव्यं। तर्हि तदपि विशिष्टं किञ्चित् स्मरणम् इति। तर्हि इदानीं
अक्षतः एव सविकल्पकस्यापि भानं भवति इत्युक्ते तर्हि प्रथमसन्निपाते एव किमर्थं सविकल्पकस्य भानं न भवति इति चेत् तदानीं किञ्चित् उच्यते न हि प्रविष्टमात्राणाम् उष्णाद् गर्भगृहादिषु अर्था न प्रतिभान्तीति गृह्यन्ते नेन्द्रियैः पुनः इति। तत्र इदानीम् आतपे बहु कार्यं कृत्वा यदा गृहं प्रविशामः तदानीं सम्यक् पदार्थानां बोधः न भवति। किञ्चित् कालानन्तरं तु इन्द्रियेणैव तादृश अर्थबोधनं भवति। इदानीं अनन्तरं यत् इन्द्रियजन्यमस्ति तस्य प्रत्यक्षत्वं नास्ति इति केनापि नोच्यते। अतः गर्भगृहादिषु इति उक्तम्। इत्युक्ते देवालये गर्भगृहे तु गवाक्षोऽपि न भवति। अतः केवलं गृहादिषु इति प्राचीन गर्भगृहे इदानीं तु लैट् भवति। प्राचीन देवालये तु केवलं तत्र तैलदीपं श्रीरङ्गे तिरुपतौ केवलं दीपः भवति। अतः तत्र आतपात् प्रविशति चेत् किमपि यथा न प्रतिभाति तथा आदौ तस्य आभासमात्रेण प्रतिभानं भवति चेदपि पश्चात् इन्द्रियैरेव तादृश अर्थबोधनं भवति। तस्मात् तस्य प्रत्यक्षत्वं नास्ति इति तु केनापि नोच्यते इत्यतः प्रथमसन्निपाते तस्य सविकल्पकस्य ज्ञानं न भवति चेदपि अनन्तरं यद् ज्ञायते तदपि इन्द्रियजन्यमेव इत्यतः सविकल्पकस्य प्रत्यक्षत्वं वक्तुं शक्यते। इदानीं परम्परया प्रत्यक्ष इदानीं तु इन्द्रियव्यापारः निर्विकल्पकज्ञानं सम्पाद्य तस्य व्यापारस्य उपरमः। अनन्तरं निर्विकल्पकज्ञानेन सविकल्पकम् उत्पद्यते इति। तर्हि इदानीं इन्द्रियजन्यत्वं नास्ति खलु सविकल्पके, तस्मात् इन्द्रियजन्यत्वाभावात् प्रत्यक्षत्वं न स्यात् इति चेत् तत्र साक्षात् इन्द्रियजन्यत्वं नास्ति चेदपि परम्परया इन्द्रियजन्यत्वं साधयितुं शक्यते इत्यतः सविकल्पकस्यापि प्रत्यक्षत्वं। यदि परम्परया इन्द्रियजन्यत्वम् इत्युच्यते तर्हि अनुमित्यादीनामपि प्रत्यक्षत्वावति चेत् तत्र सविकल्पकम् इत्यत्र प्रत्यक्षशब्दस्य रूढिः स्वीक्रियते। पङ्कजादिशब्दवत् तत्र यथा पद्मत्वावच्छिन्ने शक्तिः तत्र पङ्कात् जायते इत्यत्र यथा शक्तिः नास्ति, किन्तु पद्मत्वावच्छिन्ने केवले रूढिः स्वीक्रियते। अतः तत्र इदानीं सविकल्पकस्यापि प्रत्यक्षत्वम् अस्ति इति साधितं। शक्ति रूढिः स्वीक्रियते खलु तत्र न। इदानीं तत्र अन्यत्रापि तादृश शब्दप्रयोगः भवितुमर्हति। इदानीं तत्र वार्तिके तस्यैव दृष्टान्तत्वेन उल्लेखः कृतः। योगरूढिः नास्ति, रूढिः अस्तु। रूढिः मास्तु तत्र किमर्थं समुदाये शक्तिः कल्पनीया इत्यपेक्षया तत्र तर्हि सविकल्पके प्रत्यक्षत्वव्यवहारः कथम् इत्युक्ते वृद्धप्रयोगः वर्तते। अतः तत्र समुदायशक्तिरपि नापेक्षते। इदानीं परम्परया इन्द्रियजन्यत्वं अस्ति चेदपि अनुमित्यादिष्वपि इदानीं प्रत्यक्षत्वापत्तिः खलु। किमर्थम् आपाद्यते इत्युक्ते लक्षणमस्ति इति कृत्वा सत्यं। तर्हि इदानीम् अनुमित्यादावपि लक्षणमस्ति इति कृत्वा व्यवहारः कुतः न आपादयितुं शक्यते? यदि परिहारार्थं किं स्वीकृतं? योगरूढिः इत्युक्तं वा? रूढिः इत्युक्तम् अस्तु। तत्र अनिमित्तैव वा रूढिः स्यात्। तत्र किं वृद्धानां शब्दप्रयोगः अस्ति तावन्मात्रेण पर्याप्तं। तत्र रूढिः नापेक्षते इत्युक्तम्। इन्द्रियजन्यत्वं नापेक्षते इत्युक्ते कः अभिप्रयोजकः? तदेव निमित्तं नापेक्षते। इन्द्रियजन्यत्व निमित्तं यदस्ति तन्नापेक्षते। तन्न भवति चेदपि वृद्धानां प्रयोगः सविकल्पके प्रत्यक्ष व्यवहारः अस्ति इत्यतः सविकल्पकं प्रत्यक्षं भवितुम् इत्युक्ते लक्षणेनैव व्यवहारः सम्पादनीयः इति नास्ति, मार्गान्तरमपि अस्ति। तर्हि सविकल्पकं प्रत्यक्षम् इति जातं।
सविकल्पकस्यैव प्रत्यक्षत्वं निर्विकल्पकस्य प्रत्यक्षत्वं नास्ति इति यन्मतं तत्र इदानीं किं निर्विकल्पकमेकं ज्ञानमेव न जायते इति भावः। सत्यं हा निर्विकल्पकस्य प्रत्यक्षत्वपर्यन्तं प्रत्यक्षत्वं नास्ति, मास्तु इदानीं निर्विकल्पकं सविकल्पकमेव ज्ञानम् इत्येव प्रत्यक्षं नास्ति। नाम न सोऽस्ति निर्विकल्पकं प्रत्ययो लोके यश्शब्दानुगमादृते इति वचनं स्वीकृत्य अनुविद्धमिव ज्ञानं सर्वं शब्देन भासते। तर्हि तत्र वैयाकरणानां यन्मतं तत्र इदानीं तन्मतं खण्ड्यते लोकविरुद्धम् इत्यतः। तत्र तर्हि कीदृशं निर्विकल्पकं ज्ञानं तत्र जायते इत्युक्ते अस्तिह्यालोचनाज्ञानं प्रथमं निर्विकल्पकं बालमूकादिविज्ञान सदृशं शुद्धवस्तुजम् इत्युच्यते। तर्हि तत्र बालानां यथा चक्षुसन्निकर्षानन्तरं यादृशं ज्ञानं भवति तत्र तादृशं ज्ञानं नास्ति इति वक्तुं न शक्यते इत्यतः निर्विकल्पकमपि किञ्चित् ज्ञानम् अस्ति। शक्तिग्रहशून्यानां तर्हि इदानीं निर्विकल्पकज्ञाने किं ग्राह्यम् इत्युक्ते न विशेषो न सामान्यं तदानीम् अनुभूयते तयोराधारभूता तु व्यक्तिरेवावसीयते इति। तत्र विशेषः इत्युक्ते व्यावृत्तिर्वा तत्र किम् अन्यव्यावृत्तिर्वा अथवा अनुगतः कश्चन धर्मः इदं सर्वं नैव गृह्यते। तयोः अनुवृत्तिव्यावृत्त्योः आधारभूता या व्यक्तिः सा एव गृह्यते। इदमेव शुद्धवस्तुजम् इत्यनेन पदेन निरूपितम्। तर्हि इदानीं आधारभूता व्यक्तिः इत्युक्ते सा व्यक्तिः का भवति? व्यक्तिः जातिः इति उभयं भवति। यतः अनुगतेः आधारभूता व्यक्तिः जातिः, व्यावृत्तेः आधारभूता व्यक्तिः व्यक्तिः द्रव्यं विशेषः इति वक्तव्यं। एवं विशेषः सामान्यम् उभयं गृह्यते। सामान्यत्वं न विशेषो न सामान्यं गृह्यते इत्युक्ते विशेषत्वविशिष्टविशेषः न गृह्यते, सामान्यत्वविशिष्टसामान्यं न गृह्यते। हा सत्यं नाम तत्र सामान्यत्वं विशेषत्वम् इति न गृह्यते। व्यावृत्तिः अनुवृत्तिः न गृह्यते, तयोः आधारभूता व्यक्तिः गृह्यते। तर्हि इदानीम् अन्तिमः कश्चन प्रश्नः, निर्विकल्पकदशायाम् इदम् ईदृशम् इति वक्तुं न शक्यते, अतः तत्र आख्यातुं न शक्यते इत्यतः इदं भिन्नरूपम् इति कथं वक्तुं शक्यते इति प्रश्ने तत्र मधुक्षीरगुडादीनां माधुर्यस्यान्तता महत् तथापि अन्तता आन्तर्यं महत् माधुर्यस्यान्तर्यं महत् तथापि तदाख्यातुं सरस्वत्यापि शक्यते। अत्र कश्चन श्रुतं मया, वस्तुतः वार्तिके तु नास्ति इदं। इदं मधुक्षीरगुडादीनां यथा माधुर्यम् अस्ति चेदपि तद् आख्यातुं यथा न शक्यते, तद्वत् निर्विकल्पकज्ञानम् इति किञ्चित् भवति, किन्तु तत् कीदृशमस्ति इति यथा निरूपयितुं न शक्यते इति। तर्हि तत्र तर्हि किं गृह्यते इति चेत् तत्र निर्विकल्पकबोधेपि द्व्यात्मकस्यापि वस्तुनः ग्रहणम् इत्युच्यते। अनुवृत्तिव्यावृत्त्यात्मिका या व्यक्तिः, व्यावृत्तात्मकं यद् वस्तुमात्रं गृह्यते इति। तर्हि इदानीं न विशेषो न सामान्यम् इत्यादिना सामान्यं वा विशेषो वा न गृह्यते इत्युक्तं। तर्हि इदानीम् आगत्य पुनः द्व्यात्मकस्यापि वस्तुनः ग्रहणं भवति इत्युच्यते इति चेत् तत्र किं ग्रहणं तु केवलं शुद्धं वस्तु गृह्यते, तद् वस्तु कीदृशम् इत्युक्ते व्यावृत्ति अनुवृत्त्यात्मकं भवति इति। अतः निर्विकल्पकस्यापि इदानीं ज्ञानं भवति, तस्यापि प्रत्यक्षत्वं वक्तुं शक्यते, सविकल्पकमेव प्रत्यक्षम् इति मतं स्वीकर्तुं न शक्यते इत्येतावदुक्त्वा विरमामि। धन्यवादः। आचार्याः गोविन्दगोपालकृष्ण हेगडे वर्याः सम्यक्तया स्वीयं विषयं प्रस्तुतवन्तः। अधुना प्रार्थ्यन्ते आदर्शविनायकभट्टाः। वागीशाद्यास्सु मनसः सर्वार्थानामुपक्रमे यन्नत्वा कृतकृत्या स्युस्तन्नमामि गजाननम्।
श्री गुरुभ्यो नमः। नमस्सभाजी अधिमंचे विराजमानान् अध्यक्षवर्यान् एवं गोपालकृष्ण हेगडे वर्यान् एवं उपमंचे विराजमानान् सर्वान् विदुषः प्रणिपत्य इन्द्रियाणां प्राप्यकारित्वम् इति विषये यथामति प्रस्तूयते। इन्द्रियाणां प्राप्यकारित्वम् इत्युक्तौ सामान्यतः इन्द्रियविषये तु विचारः प्रसक्तः एव, अतः आधिक्येन नोच्यते। इन्द्रियाणि षडिन्द्रियाणि, तत्र एकम् अन्तरिन्द्रियं मनः, अन्यत् पञ्च बाह्येन्द्रियाणि। तेषां सिद्धिः अनुमानेन जायते। रूपादिज्ञानं यत्किञ्चित् करणकं कार्यत्वात् घटादिवत् इत्यादि इति अनुमानेन किञ्चित् करणं तत्र अपेक्षते, तत्तु इन्द्रियम् इन्द्रियार्थसन्निकर्षो वा इति इन्द्रियस्य सिद्धिर्जायते। ततः परं प्रत्यक्षविषये विचारः प्रसज्यते। अत्र धर्माधर्मप्रतिपादकविचारशास्त्रे कुतः इन्द्रियाणां प्राप्यकारित्वविचारः प्रसक्तः इत्युक्तौ क्वचित् उपोद्घातरूपेण किञ्चित् उच्यते। सत्संप्रयोगे पुरुषस्येन्द्रियाणां बुद्धिजन्म तत्प्रत्यक्षम् अनिमित्तं विद्यमानोपलम्भनत्वात् इति प्रत्यक्षसूत्रे, जैमिनीजे प्रत्यक्षसूत्रे भवदासेन द्विधा विभागः प्रोक्तः अर्थवर्णनवेलायां। तत्र इन्द्रियाणां सत्संप्रयोगे पुरुषस्य बुद्धिजन्म प्रत्यक्षं तत्प्रत्यक्षम् इति प्रत्यक्षलक्षणपरम्, एवं अनिमित्तं विद्यमानोपलम्भनत्वात् इति तस्य प्रत्यक्षस्य धर्मप्रमाजनकत्वे अप्रामाण्यम् इत्युक्ते धर्मप्रमाजनकत्वं नास्ति इति प्रतिपाद्यते। तस्य प्रत्यक्षस्य अप्रामाण्यम् अनेन भागेन निरूप्यते इति उक्तम्। अत्र इदानीं विचारः प्रसज्यते सत्संप्रयोगः इति शब्दस्य कः अर्थः। यदि लक्षणपरः अयं भागः तर्हि सत्संप्रयोगः इत्युक्ते सता संप्रयोगः इति वक्तव्यम्। तत्र संप्रयोगशब्देन विशिष्य प्रयोगशब्दः यदि प्राप्तिवचनः, तत्र प्राप्यकारित्वं नाम आदौ वक्तव्यं। प्राप्यकारित्वम् इत्युक्ते इन्द्रियाणि एव विषयदेशं प्राप्य तद्वस्तुनः ज्ञानं सम्पादयन्ति इति वा, अथवा विषयाः एव इन्द्रियस्थानमागत्य तयोः सम्बन्धेन ज्ञानम् उत्पद्यते इति वा। उभयथापि प्राप्यकारित्वं सम्भवति। परन्तु अत्र बौद्धाः विवदन्ते, यथा यदि प्राप्यकारित्वं स्वीक्रियते तर्हि तत्र दोषत्रयं तैः उद्भाव्यते। प्राप्यकारित्वस्वीकारपक्षे दोषत्रयम् आपाद्य अप्राप्यकारित्वं तैः स्वीक्रियते। विशिष्य पञ्च इन्द्रियाणां मध्ये चक्षुश्रोत्रयोरेव अप्राप्यकारित्वं तैः अभिमतम्। त्वगादीनां तु प्राप्यकारित्वमेव तैरपि स्वीक्रियते, तत्र विवादः एव नास्ति, सर्वैरपि स्वीक्रियते। चक्षुश्रोत्रयोर्विषये प्राप्यकारित्वं तैः न अभिप्रेतम्, अतः तत्र अप्राप्यकारित्वं प्रतिपादयन्ति। तत्र प्रथमः हेतुः, दूरात् यदि वयं पर्वते धूमं पश्यामः तदानीं ज्ञानमपि प्रत्यक्षज्ञानम् एवमेव जायते, दूरात् पर्वते धूमं पश्यामि इति। एवं शाब्दप्रत्यक्षस्थलेपि दूरात् अहं शब्दं शृणोमि इति प्रत्यक्षज्ञानं जायते। यदि प्राप्यकारित्वम् उच्यते इन्द्रियाणां, शब्दप्रत्यक्ष इति उच्यते चेत् सौकर्यं। शाब्दप्रत्यक्ष इति चेत् शाब्दबोधात्मकं यत् प्रत्यक्षं तत् स्यात्। शब्दस्य प्रत्यक्ष शब्दप्रत्यक्षस्थले दूरात् यदि शब्दः श्रूयते तर्हि दूरादहं शब्दं शृणोमि इति ज्ञानं जायते। अत्र इदानीं इन्द्रियाणां प्राप्यकारित्वपक्षस्वीकारे दोषः भवति। यथा अत्यन्तं सन्निकृष्टं भवति इदानीम् इन्द्रियम्, इन्द्रियेण अर्थस्य सन्निकर्षः जातः इति यदि उच्यते
तर्हि दूरत्वं वा सामीप्यं वा तत्र नावगम्यते। इत्युक्ते सन्निकृष्टमेव भवति, सामीप्यमेव अवगम्यते। दूरे अर्थः, दूरे शब्दः इत्यादि ज्ञानं तत्र वक्तुं न शक्यते। अतः तैः अप्राप्यकारित्वमेव प्रतिपादनीयम् इति चक्षुश्रोत्रयोः अप्राप्यकारित्वमेव तैः स्वीक्रियते। विशिष्य तेषां लक्षणमपि एवमेव तैः स्वीकृतमस्ति, कल्पनापूढम् अभ्रान्तं प्रत्यक्षम् इति। अपि च इन्द्रियम् इत्युक्ते तैः गोलकमेव इन्द्रियत्वेन स्वीकृतं। नासिका यद्दृश्यते तदेव घ्राणेन्द्रियम् इत्येवं रूपेण गोलकादीनामेव इन्द्रियत्वमपि स्वीकृतम्। अतः इदानीं दूरे अर्थः, दूरे शब्दः इत्यादि स्थले पर्वतस्य दूरे वृत्तित्वमपि प्रतिपादयितुं शक्यते। शरीरे वर्तते इन्द्रियं, पर्वतस्तु बहिः दूरे वर्तते। अतः दूरे अर्थः, दूरे शब्दः इति ज्ञानमपि सुज्ञानमेव भवति। अतः अप्राप्यकारित्वमेव स्वीकार्यम् इति ते प्रतिपादयन्ति। अपि च द्वितीयः दोषः एवमुद्भाव्यते, प्रत्यक्षविरोधः इति। यथा प्राप्यकारित्वञ्चेत् इन्द्रियमेव विषयस्थानं प्राप्नोति, तद्विषयगतं ज्ञानं सम्पादयति, प्रत्यक्षज्ञानं सम्पादयति इति वक्तव्यं। परन्तु गोलकमेव इन्द्रियम् इति उक्तं, तर्हि गोलकमेव विषयस्थानं गच्छति, नासिका एव विषयस्थानं गच्छति इति तु प्रत्यक्षविरुद्धम्। अतः प्राप्तिकारित्वम् इति अवश्यं वक्तुं न शक्यते। अप्राप्यकारित्वमेव तत्रापि स्वीकार्यम् इति द्वितीयः दोषः एवम् उद्भाव्यते। तृतीयोऽपि दोषः उद्भावयितुं शक्यते। प्राप्तिकारित्वपक्षे तु अधिष्ठानात् भिन्नं किञ्चिदिन्द्रियम् अस्ति इति आदौ निरूपणीयं, तदेव आदौ न सिद्ध्यति इति तेषाम् अभिप्रायः। यथा एकस्य पुरुषस्य एकः पुरुषः ज्वरादिरोगेण यदि बाधितः, तर्हि चिकित्सादिकमपि तस्यैव कर्तव्यम्। अन्यस्य पुरुषस्य यदि चिकित्सादिकं क्रियते तर्हि रोगबाधानिवृत्तिस्तु न जायते। एवं चिकित्सादिकं यत् क्रियते, दृष्टिदोषः यदि वर्तते तर्हि गोलकादिष्वेव चिकित्सा क्रियते, तर्हि चिकित्सितेन तेन इन्द्रियेण दर्शनादि योग्यता संपत्तिः जायते। अतः प्रत्यक्षादिदर्शनं जायते। एवं प्रत्यक्ष ज्ञानसिद्ध्यर्थं गोलकमेव तत्र कारणं भवति, अधिष्ठानात् किञ्चित् भिन्नं इन्द्रियं किमपि न भवति। अतः चिकित्सादिद्वारा, चिकित्सा इत्युक्ते कश्चन संस्कारः इति यदि वयं पश्यामः तर्हि संस्कारादिकं यत्र क्रियते तत्रैव इदानीम् इन्द्रियत्वमपि अस्ति। एवं तेनैव इन्द्रियेण प्रत्यक्षादिज्ञानं जायते। अतः अधिष्ठानात् भिन्नं किञ्चित् इन्द्रियमित्यपि न सिद्ध्यति, तेन प्राप्यकारित्वमपि कल्पयितुं न शक्यते। अतः अवश्यम् अप्राप्यकारित्वमेव कल्पनीयम् इति त्रेधा इन्द्रियाणां प्राप्यकारित्वपक्षं दूषयित्वा अप्राप्यकारित्वमेव स्वीकार्यम् इति बौद्धैः स्थाप्यते। अस्य समाधानं श्लोकवार्तिके मीमांसा मतानुसारेण एकेन वाक्येन उक्तं। सत्संप्रयोगः इत्यत्र प्रयोगशब्देन व्यापारसामान्यं गृह्यते। तेन सर्वोऽपि व्यापारः स्वीकर्तुं शक्यते। अतः इन्द्रियाणाम् एतादृशव्यापारः वर्तते येन प्रत्यक्षज्ञानं जायते। परन्तु सांख्यमतेन यत् प्राप्यकारित्वं प्रतिपाद्यते तद्यदि बौद्धमतेन निराकरिष्यते तदानीं वयमपि अप्राप्यकारित्वमेव स्वीकर्तुं शक्नुमः इत्यपि कुमारिलभट्टपादैः उक्तम्। तर्हि सांख्यमते कथं प्राप्यकारित्वं स्वीक्रियते इत्युक्तौ इन्द्रियाणां प्राप्यकारित्वम् अनुमानेन सिद्ध्यति। यथा चक्षुश्रोत्रयोः, विशिष्य त्वगादीनां तु प्राप्तिकारित्वम् अस्त्येव, अतः चक्षुश्रोत्रयोः विशिष्य साध्यते। चक्षुश्रोत्रयोः प्राप्यकारित्वम् इन्द्रियत्वात् त्वगादिवत् इति अनुमानेन
त्वगादीनां यथा प्राप्यकारित्वं तथैव चक्षुश्रोत्रयोरपि प्राप्यकारित्वम् अस्त्येव इति अनुमानेन ते साधयन्ति। तर्हि ज्ञानं कथं भवति? इन्द्रियं नाम किम् इत्युक्ते चक्षुर्नाम कनीनिकान्तर्गतं तेजः, स च अदृश्यः। तर्हि प्रत्यक्षविरोधः इति यदुक्तं बौद्धेन तत् अनेन निराकरिष्यते। इन्द्रियस्यैव अप्रत्यक्षत्वात् इन्द्रियस्य वस्तुदेशगमनम् इत्यादिकं प्रत्यक्षविरुद्धम् इति आपादितं, तदिदानीं निरस्तं भवति। यतोहि इन्द्रियस्यैव अप्रत्यक्षत्वात् प्रत्यक्षविरोधः इति प्रसक्तिरेव नास्ति इति एकं समाधानम्। एवं प्रत्यक्षज्ञानं कथं जायते इत्युक्तौ आहङ्कारिकयोः चक्षुश्रोत्रयोः या वृत्तिः सा वृत्तिः शरीरात् विनिर्गत्य अर्थं प्राप्य तद्गतज्ञानं सम्पादयति। तर्हि घटम् अहं पश्यामि इति प्रत्यक्षज्ञानं जायते। चाक्षुषप्रत्यक्षस्थले एवं प्रत्यक्षज्ञानं जायते। या वृत्तिः इति उच्यते सः व्यापारेण गृह्यते मीमांसकमते। तर्हि व्यापारसामान्यं प्रयोगशब्देन कथ्यते इति उक्तम्। अतः इदानीं प्राप्यकारित्वं सांख्यमते यथा स्वीक्रियते तथा मीमांसकमतेऽपि स्वीकर्तुं शक्यते। एवं यत् शरीरात् विनिर्गत्य अर्थं प्राप्नोति तादृशवस्तुनः ज्ञानं यज्जायते तदेव प्रत्यक्षम् इति स्वीकृतं भवति। अत्र इदानीं द्वितीयः दोषः यः उत्पादितः बौद्धेन तस्यापि पुनः समाधानमुच्यते। अधिष्ठानात् भिन्नं किञ्चिदिन्द्रियमेव नास्ति इति प्रतिपादितं। तत्र हेतुः संस्कारः उक्तः। संस्कारः यत्र क्रियते तत्रैव उपकारः जायते इति तेषाम् अभिप्रायः आसीत्, परन्तु लोके अस्य विरोधोऽपि दृश्यते। एकत्र संस्कारः अपरत्र उपकारः, तस्य फलम् अन्यत्र इति वक्तुं शक्यते। तत्र बहुधा उदाहरणानि दृश्यन्ते। यथा पादयोः तैलमर्दनं यदि क्रियते तर्हि तस्य फलं चक्षुषि अवगम्यते। एवं वृक्षस्य मूले कृषिः क्रियते परन्तु तत्फलं वृक्षस्य अग्रे जायते। एवमेव शिरोवेदनादिस्थलेपि अंगुष्ठतर्जन्योः मर्दनेन शिरोवेदना अपगच्छति इति उच्यते। तर्हि एतादृशस्थले एकत्र संस्कारः फलन्तु अन्यत्र इति लोकेऽपि दृष्टम्। तद्वदेव अत्रापि अधिष्ठाने संस्कारः इत्युक्ते आधारे संस्कारः, तस्य उपकारः आधेये भवति। तर्हि गोलकादिकम् इन्द्रियस्य अधिष्ठानं, तत्र चिकित्सादिकं क्रियते चेत् उपकारः इन्द्रियस्य जायते। तेजः यदस्ति तत्र उपकारः सिद्ध्यति। अतः इदानीं तादृशदोषोऽपि अस्मिन् पक्षे न भवति। एवं दोषत्रयं यत् प्रतिपादितं तस्य समाधानमुक्त्वा प्राप्यकारित्वं सांख्यमते एवं प्रतिपाद्यते। इतोपि पुनः प्रश्नः भवति, सूक्ष्मरूपं भवति इन्द्रियं, तस्य महत्परिमाणकस्य पर्वतस्य ज्ञानं कथं तेन जायते? यदि तादृशदेशं गत्वा इन्द्रियं प्रत्यक्षज्ञानं सम्पादयति तर्हि सूक्ष्मरूपम् इन्द्रियं पर्वतज्ञानं कथं सम्पादयति इति प्रश्नः भवति। तत्र पृथ्वग्रता इति कश्चन विशेषः स्वीक्रियते। अतः पार्थवं यावद्भवति पृथुत्वं तस्य यावद्भवति तावदधिकं वस्तुग्रहणं तेन जायते। अतः तावत् प्रत्यक्षं सिद्ध्यति इति तस्य प्राप्यकारित्वमेव प्रतिपादयन्ति सांख्याः। पुनः इदानीं प्रश्नः भवति, यदि अधिष्ठानं नश्यति तथापि इदानीं प्रत्यक्षज्ञानं जायते वा? यतोहि इन्द्रियं तु इदानीं शरीरे नास्ति, शरीरात् निर्गत। तर्हि यदा चक्षुषः निमीलनं क्रियते इन्द्रियं तु बहिरेव अस्ति,
तर्हि विनिर्गतया तया इदानीं प्रत्यक्षज्ञानं जायेत। अधिष्ठानं तु अत्रैव अस्ति इत्यतः अधिष्ठानं नष्टम् अथापि तस्य ज्ञानं भवतु इति शङ्का भवति। तस्य समाधानं दीपप्रभा यथा भवति तद्दृष्टान्तेन समाधीयते। दीपप्रभायाः मूलोच्छेदः यदि भवति, लोके तु एतादृशी प्रतीतिः नास्ति। दीपस्य मूलं नष्टम् अथापि प्रभा तिष्ठति इति तु व्यवहारः नास्ति। तत्र तन्त्रवार्तिकेपि सूर्यरश्मिविषये किञ्चित् उक्तं। सूर्यस्य उदयकाले या रश्मिः प्रसार्यते ताः एव रश्मयः अस्तकालेपि पुनः सूर्यं प्रत्यागच्छन्ति वा इति प्रश्नः भवति। तस्य समाधानमेव मुक्तं, रश्मयः क्षणिकाः, प्रतिक्षणम् उत्पद्यन्ते विनश्यन्ति। अतः भिन्नाः एव रश्मयः सूर्यात् विनिर्गच्छन्ति, पुनः अस्तसमयेपि प्रत्यागच्छन्ति इति तु नास्ति, तेषां नाशः एव इति। तद्वत् दीपप्रभायामपि मूलात् या प्रभा निस्सरति सा प्रभा क्षणिका एव भवति, तस्याः विनाशः एव जायते। अतः अधिष्ठानस्य नाशे मूलोच्छेदात् प्रभायाः अपि यथा नाशः तथा तादृश इन्द्रियस्यापि इदानीं नाशः एव भवति। अतः प्राप्यकारित्वपक्षेपि दोषः न भवति इति सांख्यैः स्वीकृतम्। परन्तु मीमांसकमते ईषदेव व्यत्यासः। तेषां चक्षुश्रोत्रयोरपि एवमेव प्राप्यकारित्वं प्रतिपादितं, परन्तु अस्माभिः तत्र शब्दप्रत्यक्षस्थले एवं नाङ्गीक्रियते। शब्दस्य विभुत्वं स्वीकृतं, नित्यत्वं स्वीकृतं, तस्य वृद्धिर्वा ह्रासो वा वक्तुं न शक्यते इत्यतः शब्दः एव श्रोत्रदेशमागच्छति। अतः प्राप्यकारित्वमेव, परन्तु विषयस्यैव इन्द्रियं प्रति आगमनम् इति स्वीकृत्य प्राप्यकारित्वम् उपवर्णितम्। अतः विस्तरात् इन्द्रियाणां प्राप्यकारित्वं प्रतिपाद्य अत्रैव विरमामि। धन्यवादः। विद्वद्भिः आदर्शविनायकभट्टैः सम्यक्तया इन्द्रियाणां प्राप्यकारित्वम् इति विषयः प्रत्यपादि, तेभ्यः धन्यवादाः। अधुना अध्यक्षवर्याः प्रार्थ्यन्ते इन्द्रियलक्षणम् इति विषयं प्रस्तुत्य आध्यक्षं वचः ब्रुवन्तु इति। सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। मान्याः दार्शनिकाः अत्र उपस्थिताः, मीमांसाशास्त्रं मया किञ्चित् अधीतमस्ति, तथा न स्मर्यते, अथवा यथा इन्द्रियार्थसन्निकर्षः इति उच्यते किल, तथा सम्पृक्तिः नास्ति। क्षेत्रान्तरे अहम् अस्मि, तस्मात् कारणात् तथा धारा नागच्छत्येव। मया किञ्चित् वक्तुम् अत्र प्रयत्नः क्रियते। मम दृष्ट्या शास्त्रं नाम विज्ञानम् इत्येव अस्ति, यतोहि साक्षादेव उक्तमस्ति, शास्त्रं शब्दविज्ञानात् असन्निकृष्टे अर्थे विज्ञानम् इति। तत्र सन्निकृष्टे अर्थे विज्ञानम् इन्द्रियं जनयति, परन्तु असन्निकृष्टे अर्थे विज्ञानं यद् जनयति तद् शास्त्रम् इत्युक्ते वस्तुतः तत्र वेदस्य विषये एव उक्तमस्ति, प्रमाणं वेदः एव भवति धर्मे, तदर्थं तत्र उक्तमस्ति। तथापि प्रायः शास्त्रं नाम वस्तुतः तादृशं तत्त्वम् एव प्रतिपादयेत् यत् वैज्ञानिकं भवति, असन्निकृष्टं भवति। अस्तु, अग्रे गच्छामः चेत् अस्माकं मीमांसाशास्त्रे तस्य निमित्तपरिष्टिः इति, तस्य धर्मस्य निमित्तं किं, प्रमाणं किं, तत् परीक्षणीयं वा न वा इति शङ्काम् उत्पाद्य परीक्षणं कर्तव्यमस्ति इति अग्रे उक्तमस्ति। तत्र धर्मप्रमाणं
परीक्षणीयं वा परीक्ष्यं वा न वा इति शङ्का नैयायिकैः क्रियते। तत्र प्रमाणोपदेशेनैव प्रमेयसिद्धिः जायते किल, तस्मात् इति। किं पुनः परीक्षणेन इति प्रश्नः नास्ति। तत्र सिद्धवल्लक्षणकथनं मात्रं न अत्र, किन्तु मीमांसायाः विचारशास्त्रत्वात् अस्य प्रमाणपरीक्षा कर्तव्या इत्येव सिद्धान्तः कृतः। अग्रे पुनः चोदनैव प्रमाणम् इति, चोदनालक्षणार्थो धर्मः इति सूत्रार्थस्य साधनाय अपि प्रत्यक्षादीनां अनिमित्तत्वं भवति इति प्रतिपादयितुं तत्र प्रत्यक्षाधिकरणं, धर्मे प्रत्यक्षाद्यगम्यत्व अधिकरणं प्रतिपादितम् अस्ति। तत्र तु सूत्रं सर्वैरपि उक्तमेव, सत्संप्रयोगे पुरुषस्य इन्द्रियाणां बुद्धिजन्म तत्प्रत्यक्षम् प्रत्यक्षम् अनिमित्तं विद्यमानोपलम्बनत्वात् इति। एवं प्रत्यक्षसूत्रं, प्रत्यक्षं तावत् इन्द्रियार्थ संप्रयोगजन्यत्वेन विद्यमान उपलम्बनत्वात् भविष्यति, धर्मे न निमित्तम् इति सामान्यः तस्य अर्थः भवति। भाष्यकारैस्तावत् तत्र सम्पूर्णमपि सूत्रं यदस्ति प्रत्यक्षस्य धर्मे अनिमित्तत्व कथनपरत्वेन प्रतिपादितम् अस्ति। अन्यत्र तु सत्संप्रयोगे पुरुषस्य इन्द्रियाणां बुद्धिजन्म तत्प्रत्यक्षम् इत्येव प्रत्यक्षलक्षणस्य प्रतिपादन परम् अस्ति। अवशिष्टं तु तस्य धर्मं प्रति अनिमित्तत्व परत्वेन व्याख्यातम् अस्ति एवं रूपेण। तत्र नैयायिकाः पुनः आक्षेपं कुर्वन्ति, प्रयोगजन्यत्वम् आभासेपि अस्ति, तत्र आभासेपि तुल्यम्, अतः तत्र नैयायिकाः इदं लक्षणं नास्ति प्रत्यक्षस्य इति, केवलम् इदं सूत्रम् अनिमित्तत्व प्रतिपादनार्थमेव प्रयुक्तम् अस्ति इत्यादि उक्त्वा, अनन्तरं तत्र इन्द्रियाण्येव भवन्ति ज्ञानस्य साधनानि। ज्ञानकर्म साधनम् इति कोशः, इन्द्रियलक्षणे ज्ञानकर्म साधनम् इन्द्रियम् इति कोशः। अतः इन्द्रियाण्येव साधनानि भवन्ति। तत्र प्रत्यक्षस्य वा भवतु अथवा सामान्यज्ञानस्य वा भवतु, प्राप्तौ इन्द्रियं साधनं भवति। इन्द्रियलक्षणं ज्ञातव्यं चेत् तत्र शास्त्रदीपिकायाम् उक्तमस्ति, यत्संप्रयुक्ते अर्थे विशदावभासं विज्ञानं जनयति तदिन्द्रियम् इति उच्यते। तच्च लक्षणं चक्षुरादिषु तथैव मनसि च अनुस्यूतम् अस्ति। तत्र न्यायशास्त्रं नैयायिकानाम् अभिप्रायः एव सर्वसम्मत अभिप्रायः भवति, तदेव किञ्चित् मया अत्र अनूद्यते, किमपि मया स्वकीयं न उच्यते, अनूद्यते। न्यायभाष्यकारेण वात्स्यायनाचार्येण स्वविषयग्रहणलक्षणत्वम् इन्द्रियसामान्यलक्षणम् इत्युक्तम्। तथैव वार्तिककारेण उद्योतकरेण स्वविषयग्रहणलक्षणत्वम् इन्द्रियाणाम् इति करणभावात् इति लक्षणम् उक्तं न्यायवार्तिके। वाचस्पतिमिश्रेण अपि तात्पर्यटीकायां यत् शरीरेण संयुक्तं सत् कारकदोष व्यतिरिक्तं साक्षात् प्रतीति साधनं तदिन्द्रियम् इति सामान्यलक्षणम् उक्तमस्ति। तदेव भाष्ये पुनः भोगसाधनम् अथवा भोगसाधनानि इत्यपि उक्तमस्ति, एवम् इन्द्रियलक्षणं सूचितमस्ति। भोगः नाम सुखदुःख साक्षात्कारः भोगः भवति। घ्राणादि इन्द्रियाणां परम्परया भोगसाधनत्वम् अस्त्येव, मनसस्तु साक्षात् तत्साधनत्वम् अस्ति। मणिकाराः गङ्गेश उपाध्यायाः अपि लक्षणद्वयम् इन्द्रियस्य प्रतिपादयन्ति, वदन्ति संगिरन्ते। तत्र स्मृत्यजनक ज्ञानहेतु मनस्संयोगाश्रयत्वम् इन्द्रियम् इति वदन्ति। तथैव
अन्यदेकं लक्षणं वदन्ति शब्देतरोद्भूत विशेषगुणानाश्रयत्वे सति ज्ञानकारण मनस्संयोगाश्रयत्वम् इति लक्षणद्वयं स्पष्टतया मणिकाराः वदन्ति। कुमारिलाचार्याणां मते अपि तेषाम् अनुरोधं स्वसंयुक्तार्थविज्ञानजनक क्षमम् इन्द्रियम् इति तेषाम् अभिप्रायः। इन्द्रियस्वरूपमुपवर्णितम् एवं रूपेण इन्द्रियस्वरूपम् उपवर्णितम् अस्ति। पुनः शास्त्रदीपिकायां पूर्वमेव उक्तमस्ति मया यत् संप्रयुक्ते अर्थे विशदावभासं भासं विज्ञानं यज्जनयति तदिन्द्रियम् इति। तत्र गागाभट्टैरपि त्रीणि इन्द्रियलक्षणानि प्रयुक्तानि वर्तन्ते, उक्तानि अभिहितानि। प्रथमं भवति इन्द्रियत्वं सम्बन्धार्थविशदावभासकत्वम् इति। द्वितीयं भवति अपरोक्षज्ञानजनकद्रव्यत्वम् इति। तृतीयं भवति ज्ञान अनाश्रयत्वे सति ज्ञानकारण मनसंयोगाश्रयत्वम् इति भाट्टचिन्तामणौ उक्तमस्ति। एवं अन्ते वक्तव्यं चेत् भाट्टैः प्रभाकरैश्च नैयायिकमतं स्वीकृतमेव वर्तते, तत्र विशेषविप्रतिपत्तिः नास्ति। गागाभट्टैः यद् उक्तम् अस्ति तदपि तत्र न्यायसम्मतं न्यायशास्त्रसम्मतम् एव भवति। मणिकारमतं सामोदं ते स्वीकुर्वन्ति गागाभट्टाचार्याः अपि। भाट्टचिन्तामणौ उक्तेषु त्रिषु लक्षणेषु आद्यद्वयं तु अन्योन्याश्रय दोषग्रस्तं भवति। तुरीयं मणिकारोक्त द्वितीयलक्षण छायारूपमिव तत्रैव अन्तर्भवति। अतः मणिकारलक्षणद्वितयम् इन्द्रियविषये समीचीनं सर्वसम्मतम् इति मे मतिः। इन्द्रियविभागस्तावत् इत्थं भवति आभ्यन्तरं हि इन्द्रियं मनः तच्च अभौतिकं सर्वविषयं। शिष्टानि तावत् पञ्चबाह्येन्द्रियाणि प्रतिनियतविषयग्रहण पटूनि भौतिकानि वर्तन्ते। पृथिव्यादि भूतगुणाः गन्धरसरूपस्पर्श शब्दाः इन्द्रियार्थाः भवन्ति। एवं सति अत्र किञ्चित् शास्त्रकारैः वैज्ञानिकं तत्त्वम् उक्तं तदेव किञ्चित् अत्र वदामि। कथमित्युक्ते वस्तुतः चक्षुर्द्वयमस्ति, श्रोत्रद्वयमस्ति, अत्र घ्राणद्वयमस्ति। कथम् इन्द्रियं पञ्च इन्द्रियाणि इति उच्यते इति कश्चन प्रश्नः अस्ति। कथं वा इन्द्रियाणां पञ्चत्वं, द्वे चक्षुषी द्वे श्रोत्रे, यतोहि व्यवहारः तथा दृश्यते, व्यवहारोपलम्भात् सप्त इन्द्रियाणि भवेयुः किल इति चेत् तत्र किञ्चित् वैज्ञानिकं तत्त्वं शास्त्रकारैः दर्शितम् अस्ति। सव्येनेन्द्रियेण अनुभूतस्य तदितरेण प्रत्यभिज्ञानस्य अनुभवसिद्धतया चक्षुस्त्वजातेः तथा श्रोत्रत्वजातेश्च एकत्वाभ्युपगमेन एकमेव चक्षुः एकमेव श्रोत्रम् इति अङ्गीक्रियते। इत्युक्ते यद्यपि श्रोत्रद्वयम् अस्ति तथापि तत्र एकमेव श्रोत्रम् एकमेव चक्षुः इति स्वीक्रियते। तदेव उक्तं सव्यदृष्टस्य इतरेण प्रत्यभिज्ञानात् इत्युक्ते वामकर्णेन केवलं तत्र सन्निकर्षः जायते, प्रत्यभिज्ञानं दक्षिणकर्णेन जायते। तथैव नेत्रस्यापि तथैव वामनेत्रेण केवलं सन्निकर्षः, दक्षिणनेत्रेण तत्र प्रत्यभिज्ञानम् इत्यर्थे उक्तमस्ति। तेन अधिष्ठान भेदेपि कार्यैकत्वस्य दर्शनात् तत्सामान्यस्य च एकत्वात् एकत्वं श्रोत्रं च चक्षुषोः श्रोत्रं चक्षुषोः एकत्वमेव प्रतिपादितम् अस्ति। अतः अत्र कथम् इति चेत् इदानीम् आधुनिककालेपि तदेव वदन्ति,
मोबैल् वामकर्णे गृहीत्वा भाषणं कर्तव्यं, दक्षिणकर्णेन न। यतोहि दक्षिणकर्णं सूक्ष्मं भवति, सन्निकर्षः तत्र न भवेत्, ज्ञानमेव तत्र विशेषेण उत्पद्यते इत्यर्थे स्यात् वैज्ञानिकानाम् अभिप्रायः। वामकर्णे अस्माभिः मोबैल् ग्रहणं कर्तव्यम्, एतत् शास्त्रे अत्र उल्लिखितमस्ति। पश्यन्तु, सव्यदृष्टस्य इतरेण प्रत्यभिज्ञानात् कथं स्पष्टरूपेण उक्तमस्ति, सव्यदृष्टस्य इति। अत्र वैज्ञानिकं तत्त्वं शास्त्रकारैः कथं गृहीतं, केवलं कल्पनया एतत् सर्वं वक्तुं शक्यते वा? न शक्यते। अस्य किञ्चित् मूलं स्यादेव। तादृशं मूलं कुत्र अस्ति, कथम् अस्ति इति अन्वेषणम् अस्माभिः साम्प्रतिकैः शास्त्रज्ञैः करणीयमस्ति। यदि न कुर्मः वयं वैज्ञानिकैः सह समकक्षं स्थानं प्राप्तुं न शक्नुमः। तद् अन्वेष्टव्यमस्ति। कथं वामकर्णेन सन्निकर्षः, दक्षिणकर्णेन ज्ञानं। प्रत्यभिज्ञानम् इत्युक्ते घटमहं जानामि इति किल, सोऽयं घटः इत्यादि प्रत्यभिज्ञानं भवति। तद् दक्षिण इन्द्रियेण स्वीक्रियते इति स्पष्टतया उल्लेखः अस्ति। एतत् किञ्चित् चिन्तनीयः विषयः अस्ति इति मे भाति। अत्र इन्द्रियाणां स्वरूपप्रतिपादने मीमांसकानां मतभेदः नास्ति। इन्द्रियलक्षणप्रतिपादने भाट्टाः अपि तच्च इन्द्रियं बाह्याम् अभ्यन्तरभेदेन द्विधा भिद्यते। बाह्यं घ्राणरसन चक्षुस्त्वक्श्रोत्ररूपेण पञ्चविधम्, आभ्यन्तरम् एकमेव मनः इत्य अभ्युपगच्छन्ति। तत्र कोऽपि क्लेशः नास्ति। चक्षुः नाम पूर्वम् उक्तमेव आदर्शभट्टैः, कनीनिकान्तरगतं तेजः इति चक्षुषः स्वरूपम्। एतत् अस्माकं मानमेयोदये विशेषेण उक्तमस्ति। जिह्वाग्रगः रसनम्, अथ जिह्वाग्रगः तोयांशो रसनं क्षितेरवयवो घ्राणं च गोणोदरे सर्वाङ्गप्रसृताश्च मारुतलवाः त्वङ्नाम कर्णोदर व्योमैव श्रवणं मनस्तु विभु तद् गेहे च कार्यावहम् इति मानमेयोदयकारस्य स्वलक्षणम् अस्ति। तद् इन्द्रियलक्षणम् एवं रूपेण अस्माकं श्लोकवार्तिकेपि अस्ति। यद्यद् तत्र उपलब्धम् अहं तद् संगृह्य कथितवान् अस्मि। उभाभ्यामपि पत्र प्रस्तोतृभ्याम् उत्तमरूपेण स्वीकृते विषये स्पष्टतया वाक्यार्थः विहितः अस्ति। तत्र संशयः नास्ति। मतभेदाः सन्त्येव। सविकल्पकमेव प्रत्यक्षं, निर्विकल्पकं प्रत्यक्षं नास्ति। निर्विकल्पकमेव प्रत्यक्षं, सविकल्पकं प्रत्यक्षं नास्ति। एवं बहुप्रकारक विचाराः सन्ति। मम स्वकीय अभिप्रायः चेत् निर्विकल्पकम् इति न भवत्येव, सविकल्पकमेव भवति। किमर्थम् इति चेत् वयं यतोहि तत्र समवायेन इदानीं गुणाः समवायेन भवन्ति किल। वर्णः रक्तवर्ण अथवा कृष्णवर्ण, अरुणवर्णः, कश्चन वर्णः अस्ति। सर्वे गुणाः, जाति गुणक्रियाः सर्वे अंशाः अपि तत्र गृह्यन्ते इति नास्ति चेदपि कश्चन एकः अंशः अवश्यमेव निर्विकल्पकप्रत्यक्षे अपि गृह्यते एव। यदि तादृश समवेत अंशः तत्र न भवति, तत्र वस्तु आकाररूपेण प्राप्तुमेव न शक्नोति। पदार्थे घनत्वं भवति। यदि वर्णः नास्ति घनत्वं भवति। जातिः नास्ति चेत् आकारः अस्त्येव। तत्र सम्पूर्णरूपेण वयं आकृतिः इति पदार्थनिर्णयं स्वीकर्तुं न शक्नुमः चेदपि आकाररूपेणैव अस्माकं सम्मुखे पदार्थः उपस्थितः भवति। अतः सर्वत्र सर्वदा सविकल्पकप्रत्यक्षमेव जायते। निर्विकल्पकप्रत्यक्षम् इति कदाचित् उच्यते, तद् प्रत्यक्षमेव नास्ति। यदि प्रत्यक्षं भवति चेत् तद् ज्ञानं जनयेदेव।
यदि ज्ञानं जनयति तत्र अवश्यमेव सगुणप्रत्यक्ष स्वीकरणीयं भवति। अतः सविकल्पकप्रत्यक्षस्य विषये सम्यक् प्रतिपादितम्। एवमेव प्राप्यकारी तत्र बौद्धाः वदन्ति इन्द्रियमेव तत्र पदार्थाकारं प्राप्य ज्ञानं जनयन्ति इति। तद्विषये सम्यक् प्रतिपादनं कृतमस्ति प्राप्यकारी इन्द्रियम् इति। अतः द्वावपि अभिनन्दनार्हौ वर्तेते। धन्यवादाः। एतादृश अवसरम् आचार्याः नवीनहोळ्ळवर्याः प्राकल्पयन्, अतः तेभ्यः अपि सन्दर्भेऽस्मिन् कार्तज्ञं विनिवेद्य अहं किञ्चित् मदीयं मतम् अत्र उपस्थापितवान्, तथैव ग्रन्थोक्तवाक्यमपि उपस्थापितवान्। अतः यदि स्वीकारार्हमस्ति स्वीकुर्वन्तु, अन्यथा अवश्यमेव त्यजन्तु इत्युक्त्वा विरमामि। धन्यवादः। अध्यक्षवर्याः स्वीयपत्रप्रस्तुत्या अध्यक्षभाषणेन च अस्मान् उदबुबुधन्। तेभ्यः नमस्कारपूर्वकं प्रणामाः, नमस्कारपूर्वकं धन्यवादाः वितीर्यन्ते। अधुना मीमांसा विद्याशाखायाः आचार्याः प्रार्थ्यन्ते तान् प्रमाणपत्रादि प्रदानेन सभाजयन्तु इति। तथैव सत्राध्यक्षाः आचार्याः चन्द्रकान्तभट्टवर्याः प्रार्थ्यन्ते गोविन्दाचार्याणां सम्माननं कुर्वन्तु इति। तथैव ते एव प्रार्थ्यन्ते आदर्शभट्टानां सम्माननं कुर्वन्तु इति। पुनरपि एकवारं सर्वेषां धन्यवादं व्याहृत्य इदं सत्रमत्रैव परिसमाप्यते इति उद्घोष्यते। भोजनसमनन्तरं झटित्येव सपादद्विवादने सर्वेपि छात्राः अत्र उपस्थिताः भवन्तु इति निवेदनम्।